ओम नमः शिवाय। चंद्र ग्रहण का समय केवल आकाशीय घटना नहीं, बल्कि हमारे जीवन में ऊर्जा और ग्रहों के प्रभावों का गहरा क्षण होता है। इस समय चंद्रमा पर राहु का ग्रहण हमारे मन, स्वास्थ्य और घर परिवार की शांति पर नकारात्मक असर डाल सकता है। ऐसे समय में शास्त्रों ने विशेष कवच और स्तोत्रों का स्मरण करने का निर्देश दिया है, जिससे ग्रहण से उत्पन्न पाप और दोषों का नाश होता है। यह चंद्र ग्रहण दोष निवारण कवच के श्रद्धा से 11 पाठ चंद्र ग्रहण के दिन करने पर राहु केतु का प्रभाव शांत होता है, पापों का क्षय होता है और घर परिवार को दिव्य सुरक्षा प्राप्त होती है। तो चलिए प्रारंभ करते हैं इस दिव्य कवच के पाठ को। अथ श्री चंद्र ग्रहण दोष निवारण कवचम ध्यानम। श्वेताभं मृगशिरोमणिं शशिधरं श्वेतांशुमिन्दीवरं बिम्बाकारमुदारमिन्दुकिरणैराभान्तमेन्दुं भजे। भक्तानां सुखदं प्रसन्नवदनं पापद्रुमच्छेत्तारं सर्वत्र प्रकटं प्रकाशममलं चन्द्रं भजे शाश्वतम् इति ध्यानम्। ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवम्। कर्कोटकविनिर्मुक्तं शिरोज्ज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत्। चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः पापदोषसमुद्भवैः। शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं। चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशे रक्षेत् दन्तपङ्क्तिप्रभाप्रदः। कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः। हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात्। नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान्। ऊरो चन्द्रशिराः पातु जानुनी जयकारकः। पादौ पायाद्दिशः सर्वा रक्षन्तु सदा मम। ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः। राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात्। शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः। कवचस्य जपात् पूर्वं पापानि क्षयमाययुः। इदं कवचम् अष्टोत्तरशतनामसमन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदम्। ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवम्। कर्कोटकविनिर्मुक्तं शिरोज्ज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत्। चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः पापदोषसमुद्भवैः। शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं। चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशे रक्षेत् दन्तपङ्क्तिप्रभाप्रदः। कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः। हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात्। नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान्।
ऊरो चन्द्रशिराः पातो जानुनी जयकारकः पादौ पायाद्दिशः सर्वा रक्षन्तु सदा मम ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात् शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः कवचस्य जपात् पूर्वं पापानि क्षयमाययुः इदं कवचम् अष्टोत्तरशतनाम समन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदं ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवम् कर्कोटकविनिर्मुक्तं शिरोज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत् चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः पापदोषसमुद्भवैः शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशि रक्षेत् दन्तपङ्क्तिप्रभाप्रदः कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात् नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान् ऊरो चन्द्रशिराः पातो जानुनी जयकारकः पादौ पायाद्दिशः सर्वा रक्षन्तु सदा मम ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात् शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः कवचस्य जपात् पूर्वं पापानि क्षयमाययुः इदं कवचम् अष्टोत्तरशतनाम समन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदं ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवम् कर्कोटकविनिर्मुक्तं शिरोज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत् चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः पापदोषसमुद्भवैः शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशि रक्षेत् दन्तपङ्क्तिप्रभाप्रदः कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात् नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान् ऊरो चन्द्रशिराः पातो जानुनी जयकारकः पादौ पायाद्दिशः सर्वा रक्षन्तु सदा मम ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात् शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः कवचस्य जपात् पूर्वं पापानि क्षयमाययुः
इदं कवचम् अष्टोत्तरशतनाम समन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदं। ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवं। कर्कोटकविनिर्मुक्तं शिरोज्ज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत्। चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः पापदोषसमुद्भवैः। शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं। चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशि रक्षेत् दन्तपङ्क्तिप्रभाप्रदः। कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात्। नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान् ऊरो चन्द्रशिराः पातु जानुनी जयकारकः। पादौ पायाद्दिशः सर्वा रक्षन्तु सदा मम ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः। राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात्। शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः कवचस्य जपात् पूर्वं पापानि क्षयमाययुः। इदं कवचम् अष्टोत्तरशतनाम समन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदं। ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवं। कर्कोटकविनिर्मुक्तं शिरोज्ज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत्। चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः पापदोषसमुद्भवैः। शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं। चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशि रक्षेत् दन्तपङ्क्तिप्रभाप्रदः। कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात्। नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान् ऊरो चन्द्रशिराः पातु जानुनी जयकारकः। पादौ पायाद्दिशः सर्वा रक्षन्तु सदा मम ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः। राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात्। शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः कवचस्य जपात् पूर्वं पापानि क्षयमाययुः। इदं कवचम् अष्टोत्तरशतनाम समन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदं। ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवं। कर्कोटकविनिर्मुक्तं शिरोज्ज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत्। चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः
पापदोषसमुद्भवैः शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशिरक्षेत् दन्तपङ्क्तिप्रभाप्रदः कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात् नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान् ऊरो चन्द्रशिराः पातु जानुनी जयकारकः पादौ पायाद्दिशः सर्वा रक्षन्तु सदा मम ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात् शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः कवचस्य जपात् पूर्वं पापानि क्षयमाययुः इदं कवचम् अष्टोत्तरशतनामसमन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदं ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवं कर्कोटकविनिर्मुक्तं शिरोज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत् चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः पापदोषसमुद्भवैः शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशिरक्षेत् दन्तपङ्क्तिप्रभाप्रदः कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात् नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान् ऊरो चन्द्रशिराः पातु जानुनी जयकारकः पादौ पायाद्दिशः सर्वा रक्षन्तु सदा मम ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात् शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः कवचस्य जपात् पूर्वं पापानि क्षयमाययुः इदं कवचम् अष्टोत्तरशतनामसमन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदं ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवं कर्कोटकविनिर्मुक्तं शिरोज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत् चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः पापदोषसमुद्भवैः शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशिरक्षेत् दन्तपङ्क्तिप्रभाप्रदः कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात् नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान्
ऊरो चन्द्रशिराः पातो जानुनी जयकारकः पादौ पायाद्दिशः सर्वा रक्षन्तु इन्दुः सदा मम ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात् शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः कवचस्य जपात् पूर्वं पापानि क्षयमाययुः इदं कवचम् अष्टोत्तरशतनाम समन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदं ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवं कर्कोटकविनिर्मुक्तं शिरोज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत् चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः पापदोषसमुद्भवैः शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशि रक्षेत् दन्तपङ्क्तिप्रभाप्रदः कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात् नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान् ऊरो चन्द्रशिराः पातो जानुनी जयकारकः पादौ पायाद्दिशः सर्वा रक्षन्तु इन्दुः सदा मम ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात् शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः कवचस्य जपात् पूर्वं पापानि क्षयमाययुः इदं कवचम् अष्टोत्तरशतनाम समन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदं ग्रहणेन समायाते दोषदृश्या प्रपीडिते स्मृत्वा मां शरणं याते तस्य शान्तिर्भवेत् ध्रुवं कर्कोटकविनिर्मुक्तं शिरोज्वालाविभूषितं कवचं धारयन् भक्तः सर्वत्र विजयी भवेत् चन्द्रमौलिर्महादेवः शरणं मम सर्वदा रक्ष मां सर्वदुःखाभ्यः पापदोषसमुद्भवैः शीतांशुः शरणं नित्यं ग्रहदोषभयापहं धारयन् मम देहेऽस्मिन् सर्वरोगनिवारणं चन्द्रकान्तोऽवतु शिरः शिरोभूषणभूषिता वदनं श्रीशशि रक्षेत् दन्तपङ्क्तिप्रभाप्रदः कण्ठं चन्द्रोऽवतु नित्यं भुजो सौम्यकिरणमयः हृदयं चन्द्रचूडेशो रक्षत्वखिलसङ्कटात् नाभिं रक्षतु चन्द्रेशः कटिं शीतांशुकान्तिमान् ऊरो चन्द्रशिराः पातो जानुनी जयकारकः पादौ पायाद्दिशः सर्वा रक्षन्तु इन्दुः सदा मम ग्रहपीडाः क्षयं यान्ति पश्यतां मम सर्वतः राहुग्रस्तस्य चन्द्रस्य यस्य दृष्टिः प्रपीडकं कवचं धारयन् भक्तः सर्वत्र सुखमाप्नुयात् शशिध्यानं जपः स्नानं ग्रहणे च विशेषतः कवचस्य जपात् पूर्वं पापानि क्षयमाययुः इदं कवचम् अष्टोत्तरशतनाम
शतनाम समन्वितं यः पठेत् शृणुयात् भक्त्या स याति परमं पदम्। श्रीचन्द्रग्रहणदोषनिवारणकवचं श्रीचन्द्रदेवार्पणमस्तु।